अवतारवरिष्ठाय रामकृष्णाय ते नमः पवित्रं चरितं यस्याः पवित्रं जीवनं तथा स्वरूपिण्यै तस्यै देव्यै नमो नमः नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय गुरु गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः साक्षात् परं ब्रह्मा तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः जन्म अनेकजन्म संकबंध विदाने आत्म्ञानदेन तस्म श्रीगुरव नम सूर्य कोटिूर्यसम निर्विघ्न कुरु मे देव्यु सर्वदा नमः शिवाय शांताय. कारणत्रयहेतवे निवेदयामि चात्मानं गतिस्त्वं परमेश्वर सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नवोऽस्तु ते वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी देवकीपरमानन्दं yeah. कृष्णं वन्दे जगद्गुरुम् ॐ गं गणपतये नमः ॐ ऐं शारदा शारदादेव्यै नमः ॐ श्रीरामकृष्णाय नमः ॐ श्री, श्री सर्वदेवदेवीस्वरूपाय श्रीरामकृष्णाय नमः ॐ ऐमिदं सोपकरणनैवेद्यम्

嗯。